अथ श्रीराघवेन्द्रस्तोत्रम्। ॐ श्रीपूर्णबोधगुरुतीर्थपयोब्धिपारा कामारिमाक्षविषमाक्षशिरस्पृशन्ति पूर्वोत्तरामिततरङ्गचरत्सु हंसा देवालिसेवितपराङ्घ्रिपयोजलग्ना जीवेश भेदगुणपूर्ति जगत्सु सत्त्वनीचोच्च भावमुखनक्रगणैः समेता दुर्वाद्यजापतिगिलैर्गुरुराघवेन्द्र वाग्देवता सरितमो विमलीकरोतु। श्रीराघवेन्द्रः सकलप्रदाता स्वपादकञ्जध्वज भक्तिमध्यः अघाद्रिसम्भेदन दृष्टिवज्रः क्षमा सुरेन्द्रो बतु मां सदाजम्। श्रीराघवेन्द्रो हरिपादकञ्ज निषेवणाल्लब्ध समस्त सम्पत् देवस्वभावो दिविजद्रुमोऽयमिष्टप्रदो मे सततं स भूयात्। भव्यस्वरूपो भवदुःखतूलसङ्घाग्निचर्यः सुखधैर्यशाली समस्तदुष्टग्रह निग्रहेशो दुरत्यजोपप्लव सिन्धुसेतुः निरस्तदोषो निरवद्यवेषः प्रत्यर्थिमूकत्वनिदानभाषः विद्वत्परिज्ञेयमहाविशेषो वाग्वैखरी निर्जितभव्यशेषः सन्तानसम्पत्परिशुद्धभक्तिविज्ञानवाग्देहसुपाठवादीन् दत्त्वा शरीरोत्थसमस्तदोषान् हत्वा सनोऽव्याद्गुरुराघवेन्द्रः यत्पादोदकसञ्चयः सुरनदी मुख्यापगासादिता सङ्ख्यानुत्तमपुण्यसङ्घविलसत्प्रख्यातपुण्यावहः दुस्तापत्रगनाशनो भुवि महावन्ध्यासु पुत्रप्रदो व्यङ्गस्वङ्गसमृद्धितो ग्रहमहापापापहस्तम् श्रये यत्पादकञ्जरजसा परिभूषिताङ्गा यत्पादपद्ममधुपायितमानसाये यत्पादपद्मपरिकीर्तनजीर्णवाचस्तद्दर्शनम् दुरितकाननदावभूतम् सर्वतन्त्रस्वतन्त्रोऽसौ श्रीमद्भवदवर्धनः विजयीन्द्रकराब्जोत्थसुधीन्द्रवरपुत्रकः श्रीराघवेन्द्रो यतिराड्गुरुर्मे स्याद्भजापहः ज्ञानभक्तिसुपुत्रायुर्यशश्रीपुण्यवर्धनः प्रतिवादिजगस्वान्तभेदचिह्नादरो गुरुः सर्वविद्याप्रवीणोऽन्यो राघवेन्द्रान्न विद्यते अपरोक्षीकृतः श्रीशः समुपेक्षितभावजः अपेक्षितप्रदातान्यो राघवेन्द्रान्न विद्यते दजादाक्षिण्यवैराग्यवाक्पाटवमुखाङ्कितः शापानुग्रहशक्तोऽन्यो राघवेन्द्रान्न विद्यते अज्ञानविस्मृतिभ्रान्तिसंशयापस्मृतिक्षयाः तन्द्राकम्पवचः कौण्ठ्यमुखाजे चेन्द्रियोद्भवाः दोषास्ते नाशमायान्ति राघवेन्द्रप्रसादतः। ॐ श्रीराघवेन्द्राय नमः इत्यष्टाक्षरमन्त्रतः जपिताद्भावितान्नित्यभिष्टार्थाः स्युर्न संशयः हन्तु नः कायजान् दोषानात्मात्मीयसमुद्भवान् सर्वानपि पुमर्थांश्च ददातु गुरुरात्मभित् इति कालत्रये नित्यम् प्रार्थनां यः करोति सः इहामुत्राप्तसर्वेष्टो मोदते नात्र संशयः अगम्यमहिमा लोके राघवेन्द्रो महायशः।